ब्राह्मणो ब्रह्मवर्चसी जायताम् आराष्ट्रे राजन्यः शूर ईशव्योतिव्याधि महारथो जायताम्। नमस्कारः श्रोतारः, संस्कृत साप्ताहिकी कार्यक्रमे भवतां हार्दिकम् अभिनन्दनम्। अहमस्मि लता, कार्यक्रमस्य उद्घोषिका। राष्ट्रस्य समृद्ध्यर्थं यजुर्वेदोक्तं राष्ट्रगीतं नूनमेव स्मरन्ति भवन्तः इति मन्ये, यस्मिन् राष्ट्रस्य उन्नत्यै बुद्धिमतां ब्रह्मवर्चस्विनां ब्राह्मणानाम् उत्पत्तेः कामना कृतास्ति। वेदमार्गानुयायिनः ब्रह्मवर्चस्विनः वयमपि स्याम इति प्रार्थनापूर्वकम् अद्यतनं संस्कृत साप्ताहिकी कार्यक्रमं समारभामहे। सर्वादौ तावत् नरेन्द्रदत्त सीमवालेन श्रूयन्तां सुमधुरम् एतत् सुभाषितम्। अन्नदानात् परं दानम् न भूतो न भविष्यति, अन्नेन धार्यते सर्वं जगत् एतच्चराचरम्। अन्नदान महादान है, जिससे बड़ा दान न कभी हुआ है और न कभी होगा, क्योंकि भोजन इस संसार की सबसे बड़ी जरूरत है। संस्कृत साहित्य सेवकाः श्रोतृवृन्दाः, संगीतेन संसिक्तमस्ति अस्माकं ज्ञान विज्ञानदं संस्कृत साहित्यम्। आयान्तु इदानीं दिव्यानन्द झा द्वारा संगीत ध्वनियुतं संस्कृत साहित्योक्तं प्रसङ्गमेकं शृण्वन्तु। न जानामि पुण्यं न जानामि तीर्थं न जानामि मुक्तिं लयं वा कदाचित्, न जानामि भक्तिं व्रतं वापि मातर गतिस्त्वं गतिस्त्वं त्वमेका भवानी। कुकर्मी कुसंगी कुबुद्धिः कुदासः कुलाचारहीनः कदाचारलीनः कुदृष्टिः कुवाक्यप्रबन्धः सदाहं गतिस्त्वं गतिस्त्वं त्वमेका भवानी। प्रजेशं रमेशं महेशं सुरेशं दिनेशं निशीथेश्वरं वा कदाचित्, न जानामि चान्यत् सदाहं शरण्ये गतिस्त्वं गतिस्त्वं त्वमेका भवानी। प्रियाः संस्कृत साप्ताहिक्याः श्रोतारः, साम्प्रतं डॉक्टर सुषमा कुमारी द्वारा संसारे समाचर्यमाणाः साप्ताहिक्यः समाचाराः संस्कृतेन श्रूयन्ताम्। राष्ट्रपतिना रामनाथ कोविन्देन राष्ट्रपतिभवने रक्षा अलंकरण समारोहे वीरता पुरस्काराः प्रदत्ताः। वित्तमन्त्रिणा प्रोक्तं यत् जम्मूकश्मीरः तीव्र विकासपथि अग्रेसरति। आगामिषु वर्षेषु राज्यस्य अस्य अर्थव्यवस्थापि द्विगुणी भविता। रेलमन्त्रिणा अश्विनी वैष्णवेन उद्देश्याधारित पर्यटन रेल भारत गौरवस्य इत्याख्यस्य रेलयानस्य शुभारम्भोद्घोषणा विहितास्ति। चीनदेशे विश्वविद्यालयेषु भारतीय छात्राणां गमनागमनं साम्प्रतमपि अनिश्चितं वर्तते। प्रधानमन्त्री नरेन्द्र मोदी उत्तरप्रदेशे जेवल स्थले नोएडा अन्ताराष्ट्रिय विमानपत्तनस्य आधारशिला संस्थापितवान्। राष्ट्रपतिना रामनाथ कोविन्देन संसदः सेंट्रल सभागारे संविधान दिवस समारोहस्य नेतृत्वं विहितम्। प्रधानमन्त्रिणा मन की बात कार्यक्रमे स्वीयोद्गाराः प्रकटिताः। भारतदेशस्य प्रत्याशी प्रवीण सिन्हा इंटरपोल कार्यकारी समित्याम् एशियायाः प्रतिनिधिः चितोऽस्ति। श्रोतृजनाः, इदानीं ज्ञानविज्ञानाख्यं प्रभागं प्रस्तोष्यामः, यत्र शास्त्रज्ञाः संस्कृतविद्वांसः शास्त्रपरकान् स्वीयान् विचारान् उपस्थापयन्ति। आयान्तु तावत् विद्वत् श्रेण्यां कः अद्य विद्वान् अस्मान् उपकरोति इति ज्ञातुं चलामः युवराज भट्टरायिं प्रति।
संस्कृत साहित्य जगतः प्रख्यातः साहित्यकारः विशेषतः कथाकारः यो हि नित्यनूतन कथा प्रणयनेन संस्कृत साहित्य श्री संवर्धने निरतः अस्ति। कथा प्रकथनं लेखनं च तस्य रक्तधारासु प्रवहति। तादृशः देशस्य मूर्धन्यः संस्कृत कथाकारः डॉक्टर नारायण दासः अद्य अस्माभिः साकं सम्भाषणार्थम् उपस्थितोऽस्ति। यो हि कलिकातायाः नरेन्द्रपुरस्थे रामकृष्ण मिशन आवासीय स्वयं शासित विद्यालये संस्कृत विभागाध्यक्षत्वेन कार्यपरो वर्तते। असौ कथा सरित् इत्याख्यायाः प्रसिद्ध संस्कृत कथा पत्रिकायाः सम्पादकः अपि अस्ति। मान्य महोदयः, भवतः हार्दं स्वागतं व्याहरामि संस्कृत साप्ताहिकी कार्यक्रमेऽस्मिन्। नमो नमः। मान्य महोदय, यद्यपि संस्कृत वाङ्मयस्य गद्यपद्य नाट्य चम्पू प्रभृतयः बहुविधाः साहित्यिक विधाः सन्ति, तथापि भवान् संस्कृत कथा लेखने सविशेषं किमर्थं प्रवृत्तः इति विषये बोधयतु कृपया। भवता अतीव उत्तमः प्रश्नः कृतः। संस्कृत भाषा भवतु, आङ्ग्ली वा भवतु, ओडिया भवतु वा बेङ्गली, इदं तु निश्चप्रचं यत् कस्यामपि भाषायां प्रथमो वाग्व्यापारः सरसगद्येन, संवादेन, संलापेन, सत्कथया एव भवति। परन्तु कालक्रमेण परिवर्तिनि जगति पद्यं श्रुतिसहितं स्वप्राधान्यम् उद्घोषयति। गद्यं तु सरससंलापेषु, विदग्धप्रलापेषु, विप्रलब्धविलापेषु वा समृद्धं सत्तपि लोकयात्रायां विलीनं भवति। उत्तमवृद्धेन श्रावितां कथां मनसि निधाय बाल लोकयात्राम् अनुवर्तयति। भाषाशिक्षणस्य वाग्व्यापारस्य स्रोतम् उत्कायमानस्य श्रोतुः इदमेव प्रथमा प्रवृत्ति कथाश्रवणाय। अतः बहवः कवयः अपि कथां लिखन्ति। मह्यं कथालेखनम् अतीव रोचते। अहम् अतः अधिकतया कथाः एव लिखितवान्। नारायणदास महोदय, एवं तु संस्कृतस्य कथालेखन प्रकथन परम्परा अतिशय प्राचीना अस्ति। भवता अस्मिन् क्षेत्रे का नूतनता आनीयते तदपि श्रोतृजनेभ्यः प्रोच्यताम्। उत्तमः प्रश्नः कृतः भवता। प्राचीनकथाः दीर्घ समासबहुलाः सत्यः अपि सरसाः आसन्। कादम्बरी इत्यादि कथासु अपि एकपदेन पदद्वयेन निर्मितानि अतीव सरलानि वाक्यानि सन्ति। अतः तत्सारल्यं वयं यदि आधुनिककथासु संरक्ष्य कथाः लिखामः तर्हि आधुनिकपाठकानाम् अनुगुणं स्यात्। यतोहि अधुना शास्त्रीयरीत्या संस्कृतस्य अध्ययनं कोऽपि न करोति। अतः यथा सर्वः अपि पाठकवर्गः, साधारणपाठकवर्गः अपि यथा बोद्धुं शक्नोति तथा कथालेखनं भवेत्। महोदय, सम्प्रति विविधासु भाषासु प्राच्य पाश्चात्य साहित्यिक परम्पराणां मिश्रीकरणस्य प्रचलनं दरीदृश्यते। किं संस्कृतेऽपि इदं दृश्यते? सत्यं वदति भवान्। तदपि संस्कृते प्रवर्तते एव। वस्तुतः प्राच्य पाश्चात्य मिश्रीकरणम् इत्युक्ते किम्? प्राच्ये यदस्ति तत्र पाश्चात्यस्य मिश्रीकरणं वा पाश्चात्ये यदस्ति तत्र प्राच्यस्य मिश्रीकरणं वा पाश्चात्ये यदस्ति तस्य अनुवादमात्रं। तत् भावात्मकं, विषयात्मकं, आकारात्मकं, समाजानुगुणं वा भवेत्। परन्तु सर्वत्र द्रष्टव्यं संस्कृतभाषा एका अतिपुरातनी, सुसमृद्धा, सुसंस्कृता भाषा वर्तते। अतः संस्कृतमर्यादाम् अनुसृत्य आकार प्रकार विषयादिगतं मिश्रीकरणं किञ्चित् दूरं यावत् मानितुं शक्यम्। यथा संस्कृतसाहित्ये मया प्रथमतया स्वसकथाः, डिक्टेटिव् स्टोरीस्, त्रासदकथाः, हरर् स्टोरीस् लिखिताः सम्पूर्णतया भारतीयशैल्या। तत्र पाश्चात्यशैल्या नास्ति। नाममात्रं तत्र स्वसकथाः, त्रासदकथाः सन्ति, किन्तु भारतीय दर्शनस्य, भारतीय साहित्यस्य तत्र प्रभावः द्रष्टुं शक्यः। तथैव यदा हर्षदेव माधव महोदयः तस्य गजल काव्येषु संस्कृतछन्दांसि अनुसृत्य लिखति, यदा सः हाइकु काव्यं वसन्ततिलक छन्दसा लिखति, तदा एव संस्कृतमर्यादा अक्षुण्णा भवति। अतः तादृक् अनुकरणं संस्कृते कर्तुं शक्यते। डॉक्टर दासवर्य, भवान् कथा सरित् इत्याख्यां कथापत्रिकामपि सम्पादयति। कथापत्रिकायाः प्रारम्भस्य यात्राविषये उच्यतां कृपया। सत्यमेव। प्रतिभासं प्रत्येकं विधायाः विशिष्टाः पत्रिकाः भवन्ति। यथा केवलं कथापत्रिकाः, केवलं पद्यपत्रिकाः, केवलम् आधुनिककाव्यमयी पत्रिका, केवलं नाटकपत्रिका,
एवं बहुविधाः पत्रिकाः भवन्ति। तर्हि संस्कृतभाषायाः किमर्थं नास्ति? यदि वयं संस्कृतस्य वैशिष्ट्यं प्रतिपादयितुम् इच्छामः, संस्कृतस्य तत् गौरवशिखरं पुनः प्रापयितुम् इच्छामः, तर्हि संस्कृते अपि सर्वं भवेत् इति मम मतम्। अतः संस्कृते एतन्नास्ति तन्नास्ति इति यदा अहं दुःखितः आसम्, तदा अस्मदाचार्यैः अच्युतानन्ददासमहोदयैः तथा आचार्यैः वनमाली विश्वालमहोदयैः च नितरां प्रेरितः अहम् अस्याः पत्रिकायाः आरम्भं कृतवान् 2025 संवत्सरे। इदानीम् एषा कथापत्रिका षोडशी जाता अस्ति। अस्याः इदानीं यावत् 34 तरङ्गाः प्रवाहिताः सन्ति संस्कृतकथासागरे। सहस्राधिकाः कथाः, 200 अनुदितकथाः, टूप् कथाः, बालकथाः, स्मृतिकथाः एवं विविधविधाः कथाः अत्र प्रकाशिताः भवन्ति। एतत्तु अस्याः पत्रिकायाः अतीव महत्त्वम् अस्ति। अत्र अनुदिताः समृद्धकथाः विशेषाङ्काः अपि आगच्छन्ति। भारतीयकथाविशेषाङ्कः, वैदेशिककथाविशेषाङ्कः इति 4 विशेषाङ्काः अपि प्रकाशिताः सन्ति। तेन वयं सर्वविधसाहित्यस्य स्वारस्यं कथापत्रिकायाम् अस्यां प्राप्तुं शक्नुमः। महोदय, अन्ते अहं प्रष्टुमिहे यत् भवान् नूतन कथाकारेभ्यः किं सन्देशं दातुमिहते? वस्तुतः अधुना के सन्ति संस्कृतस्य पाठकाः, नूतनकथाकाराः वा? नूतनकथाकाराः तु तदा ते भविष्यन्ति यदा 100 कथाः पठिष्यन्ति। संस्कृतसाहित्यस्य सर्वविधाः कथाः, पञ्चतन्त्रस्य, कादम्बर्याः, हृतोपदेशस्य एवं याः विविधाः कथाः सन्ति, ताः सर्वाः अपि कथाः, साहित्यस्य सर्वविधाः अपि कथाः, इतरभाषाणां मूलकथाः, अनुदितकथाः अपि यदि ते निरन्तरं पठिष्यन्ति, अपि च शुद्धं संस्कृतं यदि ते लेखितुं प्रभविष्यन्ति, तदा एव ते कथासाहित्यस्य कथाकाराः। अतः ये नवोदिताः कथाकाराः लिखन्ति, मम अयम् अनुरोधः अस्ति, ते अवश्यं लिखन्तु, किन्तु निश्चयेन अधिकं पठन्तु। अधिकं यदि पठिष्यन्ति, विविधप्रकारकाः कथाः, वैदेशिककथाः, तेषां कथाकाराणां याः शैल्यः सन्ति, सर्वमपि ते आत्मसात् कृत्वा निश्चयेन नवोदितकथाकाररूपेण ते प्रतिष्ठिताः भविष्यन्ति। तेषाम् अभ्युदयः भवतु इति एव मम आशा। संस्कृतकथासु आधुनिकपाठकसमाजं विलोक्य वयं सारल्यं, लाघवं, समाजानुगतविषयं च योजयितुं पारयामः। अतः वयं जानीमः आगामिनि युगे संस्कृतसाहित्यम् अतिसमृद्धं भूत्वा भारतं पुनः विश्वगुरुपदं प्रापयिष्यति। अतः अस्माकं सर्वेषाम् अपि कविबान्धवानाम् अयं प्रयासः भवतु, प्राच्यशैल्या वयं संस्कृतसाहित्यं नित्यनूतन कथासाहित्येन अवश्यं पूरयिष्यामः। तेन आगामि साहित्ययुगम् अपि सुसमृद्धं करिष्यामः। अस्माभिः साकं सम्भाषणाय भवते आकाशवाणी पक्षतः भूरि भूरि धन्यवादाः। धन्यवादाः सर्वेभ्यः, नमो नमः। सम्मानार्हाः श्रोतृजनाः, संस्कृत दिग्दर्शने प्रभागे साम्प्रतं संस्कृत जगतः गतिविधीन् संकलय्य प्रस्तौति सुनील जोशी। मध्यप्रदेश प्रशासनद्वारा उत्कृष्ट संस्कृत साहित्य सर्जनायाः कृते विगतो वर्षद्वयस्य प्रसिद्धः शिखर सम्मानः मूर्धन्य कविभ्यां दतिया स्थिताय प्रोफेसर रामेश्वर प्रसाद गुप्त वर्याय, जबलपुर स्थिताय आचार्य रहस बिहारी द्विवेदी वर्याय च प्रदानस्य घोषणा कृता। अस्य सम्मानस्य कृते प्रत्येकं विदुषे 1,00,000 रूप्यात्मकः पुरस्कार राशिः प्रदास्यते। संस्कृत भारती संघटन द्वारा सद्य एव 3 दिवसीयम् अखिल भारतीयम् उपवेशनम् उत्तर प्रदेशस्थ मेरठ विश्वविद्यालये आयोजितम्। समग्र भारतात् 400 दायित्ववन्तः चिताः संस्कृत कार्यकर्तारः एतस्मिन् सम्मेलने भागग्रहणं कृतवन्तः। संस्कृत क्षेत्रे करणीयानां कार्याणां योजनानां शिक्षानीति विषये च अत्र बृहद् चिन्तनं समीक्षिता च जाता।
कविकुल गुरु कालिदास संस्कृत विश्वविद्यालय द्वारा दिवंगताय संस्कृत मनीषिणे आचार्य सत्यव्रत शास्त्रिणे श्रद्धा कुसुमानि समर्पितानि। कुलगुरुणा आचार्य श्रीनिवास वरखेड़ी वर्येण सहितैः अन्याचार्यैः विश्वविद्यालय परिसरे आयोजिते श्रद्धांजलि समारोहे प्रदत्तानि श्रद्धा कुसुमानि। श्रोतारः अत्र तावत् एकं बालबोधकं मनोरञ्जकं तथापि शिक्षाप्रदं प्रभागं समादाय समुपस्थिता अस्ति डॉक्टर साधना शर्मा। बालाः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति सिंहः वृषभाश्च। एकदा 3 वृषभाः परस्परं मित्राणि आसन्। ते एकत्र मिलित्वा वसन्तः, चरन्तः, क्रीडन्तः आसन्। तस्मिन् क्षेत्रे एव एकः सिंहः अपि आसीत्। सः सिंहः बहुवारं वृषभाणाम् उपरि आक्रमणम् अकरोत्, किन्तु ते वृषभाः अपि मिलित्वा प्रत्याक्रमणं कुर्वन्ति स्म, येन सिंहः वारं वारं पलायनं करोति स्म। इदानीं सिंहः एकम् उपायं विचार्य एताः वार्ताः क्षेत्रे प्रसारितवान् यत् तेषु वृषभेषु एकः वृषभः अस्ति यः मित्रे वञ्चयति। अनेन वृषभस्य मनसि सन्देहः प्राविशत्। इदानीं तेषु वैमत्यं जातम्। इदानीं ते मिलित्वा वसनं, चरणं, क्रीडनं न कुर्वन्तः आसन्। ते पृथक् पृथक् जाताः। केषुचित् मासेषु पृथक् पृथक् जायमानान् वृषभान् मारयित्वा सिंहः खादितवान्। वस्तुतः बालाः, ते पृथक् भूत्वा एव मृताः। अतः एकतायां बलम् अस्ति। मान्याः, एकं भारतं श्रेष्ठं भारतम् इति भागे अधुना मुदिता वेतालद्वारा भाषात्रये 5 वाक्यानि श्रूयन्ताम्। प्रथमं वाक्यमस्ति भारतं जगतः दीर्घतमं गणतंत्रमस्ति। पहला वाक्य है भारत विश्व का विशालतम गणतंत्र है। मराठी में भारत विश्वात सर्वात मोठे प्रजासत्ताक राज्य आहे। द्वितीयं वाक्यमस्ति भारतीय गणतंत्रस्य मूलं संविधानं वर्तते। दूसरा वाक्य है भारतीय गणतंत्र का मूल संविधान है। मराठी में भारतीय प्रजातंत्राचे मुळात संविधान आहे। तृतीयं वाक्यमस्ति भारतीय संविधानस्य रचना 1949 वर्षे नवंबर मासस्य 26 दिनांके अभवत्। तीसरा वाक्य है भारतीय संविधान की रचना 26 नवंबर 1949 में हुई। मराठी में भारतीय संविधानाची रचना 26 नोव्हेंबर 1949 ला झाली। चतुर्थं वाक्यमस्ति नवंबर मासस्य 26 दिने संविधान दिवसः आचर्यते। चौथा वाक्य है 26 नवंबर को संविधान दिवस होता है। मराठी में 26 नोव्हेंबरला प्रजासत्ताक दिवस साजरा केला जातो। पंचमं वाक्यमस्ति संविधानस्य प्रवर्तनं 1950 वर्षे जनवरी मासस्य 26 तिथौ अभवत्। पांचवा वाक्य है संविधान 1950 में 26 जनवरी के दिन लागू हुआ। मराठी में देशाचे संविधान 26 जानेवारी 1950 च्या दिवशी सुरू झाले। धन्यवादाः। श्रोतृवृन्दाः, अग्रिमे आन्वीक्षिके अनुभागे गतसप्ताहे इतिहासे घटितान् घटनाक्रमान् अत्र प्रस्तौमः। नवंबर मासस्य 26 दिनांके भारतस्य संविधान दिवसः आमान्यते। संविधान दिवसः राष्ट्रिय विधि दिवसत्वेनापि प्रसिद्धः अस्ति। गतशताब्दस्य 49तमे वर्षे भारतीय संविधान सभायां भारतीयं संविधानम् उपस्थापितम् आसीत्। भारतीय संविधानस्य निर्माणे डॉक्टर भीमराव अम्बेडकरस्य योगदानं स्मर्तुं दिवसोऽयं परिपाल्यते। सुधियः श्रोतारः, अद्यतने कार्यक्रमे अत्रैव अवसानं संघोषयामः। कार्यक्रमस्य विषये स्वीय विचारान् अवश्यं सम्प्रेषयन्तु। अस्माकं ईमेल सङ्केतोऽस्ति संस्कृतसाप्ताहिकी@gmail.com। नमो नमः।